श्री गणेश दुर्ग स्तोत्र। श्री कृष्ण उवाच। वद शिव महानाथ पार्वती रमणेश्वर दैत्य संग्राम वेलायां स्मरणीयं किमीश्वर। ईश्वर उवाच। शृणु कृष्ण प्रवक्ष्यामि गुह्याद् गुह्यतरं महत् गणेश दुर्ग दिव्यं च शृणु वक्ष्यामि भक्तितः। त्रिपुरा वध वेलायां स्मरणीयं कमीश्वरं दिव्य दुर्ग प्रसादेन त्रिपुराणां वधः कृतः। श्रीकृष्ण उवाच। हेरम्बस्य दुर्गमिदं वद त्वं भक्तवत्सलम्। ईश्वर उवाच। शृणु वत्स प्रवक्ष्यामि दुर्गं वैनायकं शुभम्। संग्रामे च श्मशाने च अरण्ये चोरसंकटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्। प्राच्यां रक्षतु हेरम्बः आग्नेयामग्नितेजसा याम्यां लम्बोदरो रक्षेत् नैऋत्यां पार्वती सुतः। प्रतीच्यां वक्रतुण्डश्च वायव्यां वरद प्रभुः। गणेशः पातु औदिच्याम् ईशान्यामीश्वरस्तथा। ऊर्ध्वं रक्षेद्धूम्रवर्णो यदस्थात् पापनाशनः। एवं दश दिशो रक्षेत् हेरम्बो विघ्ननाशनः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः कोटिजन्म कृतं पापम् एकावृत्तेन नश्यति। गणेशाङ्गारशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं च रचितं येन त्रैलोक्यवशमानयेत्। मात्रागम सहस्राणि सुरापानशतानि च तत्क्षणात्तानि नश्यन्ति गणेशतीर्थवन्दनात्। नैवेद्यं वक्रतुण्डस्य नरो भुङ्क्ते तु भक्तितः राज्यदानसहस्राणि तेषां फलमवाप्नुयात्। कदाचित् पठ्यते भक्त्या हेरम्बस्य प्रसादतः शाकिनी डाकिनी भूतं प्रेत वेताल राक्षसाः ब्रह्म राक्षस कूष्माण्डाः प्रणश्यन्ति च दूरतः। भूर्जे वा ताडपत्रे वा दुर्गं हेरम्बमालिखेत्। करमूले धृतं येन करस्थाः सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। कल्पकोटिसहस्राणि शिवलोके महीयते। लिंगदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेस्तवनात् फलम्। श्रीकृष्ण उवाच। वद शिव महानाथ पार्वती रमणेश्वर दैत्य संग्राम वेलायां स्मरणीयं किमीश्वर। ईश्वर उवाच। शृणु कृष्ण प्रवक्ष्यामि गुह्याद् गुह्यतरं महत् गणेश दुर्ग दिव्यं च शृणु वक्ष्यामि भक्तितः। त्रिपुरा वध वेलायां स्मरणीयं कमीश्वरं दिव्य दुर्ग प्रसादेन त्रिपुराणां वधः कृतः। श्रीकृष्ण उवाच। हेरम्बस्य दुर्गमिदं वद त्वं भक्तवत्सलम्। ईश्वर उवाच। शृणु वत्स प्रवक्ष्यामि दुर्गं वैनायकं शुभम्। संग्रामे च श्मशाने च अरण्ये चोरसंकटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्। प्राच्यां रक्षतु हेरम्बः आग्नेयामग्नितेजसा याम्यां लम्बोदरो रक्षेत् नैऋत्यां पार्वती सुतः। प्रतीच्यां वक्रतुण्डश्च वायव्यां वरद प्रभुः। गणेशः पातु औदिच्याम् ईशान्यामीश्वरस्तथा ऊर्ध्वं रक्षेद्धूम्रवर्णो यदस्थात् पापनाशनः। एवं दश दिशो रक्षेत् हेरम्बो विघ्ननाशनः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः कोटिजन्मकृतं पापम् एकावृत्तेन नश्यति। गणेशाङ्गारशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चरचितं येन त्रैलोक्यवशमानयेत्। मात्रागमसहस्राणि सुरापानशतानि च तत्क्षणात्तानि नश्यन्ति गणेशतीर्थवन्दनात्। नैवेद्यं वक्रतुण्डस्य नरो भुङ्क्ते तु भक्तितः राज्यदानसहस्राणि तेषां फलमवाप्नुयात्। कदाचित् पठ्यते भक्त्या हेरम्बस्य प्रसादतः शाकिनी डाकिनी भूतं प्रेतवेतालराक्षसाः ब्रह्मराक्षसकूष्माण्डाः प्रणश्यन्ति च दूरतः। भूर्जे वा ताडपत्रे वा दुर्गं हेरम्बमालिखेत्। करमूले धृतं येन करस्थाः सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथिवीदानशतानि च गजदानसहस्रं च गणेस्तवनात् फलम्। श्रीकृष्ण उवाच वद शिव महानाथ पार्वती रमणेश्वर दैत्यसंग्रामवेलायां स्मरणीयं किमीश्वर। ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्याद् गुह्यतरं महत्। गणेशदुर्गदिव्यं च शृणु वक्ष्यामि भक्तितः। त्रिपुरवधवेलायां स्मरणीयं कमीश्वर। दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः। श्रीकृष्ण उवाच हेरम्बस्य दुर्गमिदं वद त्वं भक्तवत्सलम्। ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गं वैनायकं शुभम्। संग्रामे च श्मशाने च अरण्ये चोरसंकटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्। प्राच्यां रक्षतु हेरम्बः आग्नेयामग्नितेजसा याम्यां लम्बोदरो रक्षेत् नैऋत्यां पार्वतीसुतः। प्रतीच्यां वक्रतुण्डश्च वायव्यां वरद प्रभुः। गणेशः पातु औदिच्याम् ईशान्यामीश्वरस्तथा ऊर्ध्वं रक्षेद्धूम्रवर्णो यदस्थात् पापनाशनः। एवं दश दिशो रक्षेत् हेरम्बो विघ्ननाशनः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः कोटिजन्मकृतं पापम् एकावृत्तेन नश्यति। गणेशाङ्गारशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चरचितं येन त्रैलोक्यवशमानयेत्। मात्रागमसहस्राणि सुरापानशतानि च तत्क्षणात्तानि नश्यन्ति गणेशतीर्थवन्दनात्। नैवेद्यं वक्रतुण्डस्य नरो भुङ्क्ते तु भक्तितः राज्यदानसहस्राणि तेषां फलमवाप्नुयात्। कदाचित् पठ्यते भक्त्या हेरम्बस्य प्रसादतः शाकिनी डाकिनी भूतं प्रेत वेताल राक्षसाः ब्रह्म राक्षस कूष्माण्डाः प्रणश्यन्ति च दूरतः। भूर्जे वा ताडपत्रे वा दुर्गं हेरम्बमालिखेत्। करमूले धृतं येन करस्थाः सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। कल्पकोटिसहस्राणि शिवलोके महीयते। लिंगदानसहस्राणि पृथ्वीदानशतानि च। गजदानसहस्रं च गणेस्तवनात् फलम्। श्रीकृष्ण उवाच। वद शिव महानाथ पार्वती रमणेश्वर। दैत्य संग्राम वेलायां स्मरणीयं किमीश्वर। ईश्वर उवाच। शृणु कृष्ण प्रवक्ष्यामि गुह्याद् गुह्यतरं महत्। गणेश दुर्ग दिव्यं च शृणु वक्ष्यामि भक्तितः। त्रिपुरा वध वेलायां स्मरणीयं कमीश्वरं। दिव्य दुर्ग प्रसादेन त्रिपुराणां वधः कृतः। श्रीकृष्ण उवाच। हेरम्बस्य दुर्गमिदं वद त्वं भक्तवत्सलम्। ईश्वर उवाच। शृणु वत्स प्रवक्ष्यामि दुर्गं वैनायकं शुभम्। संग्रामे च श्मशाने च अरण्ये चोरसंकटे। नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्। प्राच्यां रक्षतु हेरम्बः आग्नेयामग्नितेजसा। याम्यां लम्बोदरो रक्षेत् नैऋत्यां पार्वती सुतः। प्रतीच्यां वक्रतुण्डश्च वायव्यां वरद प्रभुः। गणेशः पातु औदिच्यां ईशान्यामीश्वरस्तथा। ऊर्ध्वं रक्षेद्धूम्रवर्णो यदस्थात् पापनाशनः। एवं दश दिशो रक्षेत् हेरम्बो विघ्ननाशनः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः। कोटिजन्म कृतं पापं एकावृत्तेन नश्यति। गणेशाङ्गारशेषेण दिव्यदुर्गेण मन्त्रितं। ललाटं च रचितं येन त्रैलोक्यवशमानयेत्। मात्रागम सहस्राणि सुरापानशतानि च तत्क्षणात्तानि नश्यन्ति गणेशतीर्थवन्दनात्। नैवेद्यं वक्रतुण्डस्य नरो भुङ्क्ते तु भक्तितः। राज्यदानसहस्राणि तेषां फलमवाप्नुयात्। कदाचित् पठ्यते भक्त्या हेरम्बस्य प्रसादतः। शाकिनी डाकिनी भूत प्रेत वेताल राक्षसाः ब्रह्म राक्षस कूष्माण्डाः प्रणश्यन्ति च दूरतः। भूर्जे वा ताडपत्रे वा दुर्गं हेरम्बमालिखेत्। करमूले धृतं येन करस्थाः सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। कल्पकोटिसहस्राणि शिवलोके महीयते। लिंगदानसहस्राणि पृथ्वीदानशतानि च। गजदानसहस्रं च गणेस्तवनात् फलम्। श्रीकृष्ण उवाच। वद शिव महानाथ पार्वती रमणेश्वर। दैत्य संग्राम वेलायां स्मरणीयं किमीश्वर। ईश्वर उवाच। शृणु कृष्ण प्रवक्ष्यामि गुह्याद् गुह्यतरं महत्। गणेश दुर्ग दिव्यं च शृणु वक्ष्यामि भक्तितः। त्रिपुरा वध वेलायां स्मरणीयं कमीश्वरं। दिव्य दुर्ग प्रसादेन त्रिपुराणां वधः कृतः। श्रीकृष्ण उवाच। हेरम्बस्य दुर्गमिदं वद त्वं भक्तवत्सल। ईश्वर उवाच। शृणु वत्स प्रवक्ष्यामि दुर्गं वैनायकं शुभम्। संग्रामे च श्मशाने च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्। प्राच्यां रक्षतु हेरम्बः आग्नेयामग्नितेजसा याम्यां लम्बोदरो रक्षेत् नैऋत्यां पार्वतीसुतः। प्रतीच्यां वक्रतुण्डश्च वायव्यां वरदप्रभुः। गणेशः पातु औदिच्याम् ईशान्यामीश्वरस्तथा। ऊर्ध्वं रक्षेद्धूम्रवर्णो यदस्थात् पापनाशनः। एवं दश दिशो रक्षेत् हेरम्बो विघ्ननाशनः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः कोटिजन्म कृतं पापम् एकावृत्तेन नश्यति। गणेशाङ्गारशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवशमानयेत्। मात्रागम सहस्राणि सुरापानशतानि च तत्क्षणात्तानि नश्यन्ति गणेशतीर्थवन्दनात्। नैवेद्यं वक्रतुण्डस्य नरो भुङ्क्ते तु भक्तितः। राज्यदानसहस्राणि तेषां फलमवाप्नुयात्। कदाचित् पठ्यते भक्त्या हेरम्बस्य प्रसादतः। शाकिनी डाकिनी भूत प्रेत वेताल राक्षसाः ब्रह्म राक्षस कूष्माण्डाः प्रणश्यन्ति च दूरतः। भूर्जे वा ताडपत्रे वा दुर्गं हेरम्बमालिखेत्। करमूले धृतं येन करस्थाः सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथिवीदानशतानि च गजदानसहस्रं च गणेस्तवनात् फलम्। श्रीकृष्ण उवाच। वद शिवमहानाथ पार्वती रमणेश्वर। दैत्यसङ्ग्रामवेलायां स्मरणीयं किमीश्वर। ईश्वर उवाच। शृणु कृष्ण प्रवक्ष्यामि गुह्याद्गुह्यतरं महत्। गणेशदुर्गदिव्यं च शृणु वक्ष्यामि भक्तितः। त्रिपुरवधवेलायां स्मरणीयं कमीश्वर। दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः। श्रीकृष्ण उवाच। हेरम्बस्य दुर्गमिदं वद त्वं भक्तवत्सल। ईश्वर उवाच। शृणु वत्स प्रवक्ष्यामि दुर्गं वैनायकं शुभम्। संग्रामे च श्मशाने च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्। प्राच्यां रक्षतु हेरम्बः आग्नेयामग्नितेजसा याम्यां लम्बोदरो रक्षेत् नैऋत्यां पार्वतीसुतः। प्रतीच्यां वक्रतुण्डश्च वायव्यां वरदप्रभुः। गणेशः पातु औदिच्याम् ईशान्यामीश्वरस्तथा। ऊर्ध्वं रक्षेद्धूम्रवर्णो यदस्थात् पापनाशनः। एवं दश दिशो रक्षेत् हेरम्बो विघ्ननाशनः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः कोटिजन्म कृतं पापम् एकावृत्तेन नश्यति। गणेशाङ्गारशेषेण। दिव्यदुर्गेण मन्त्रितं ललाटं चरचितं येन त्रैलोक्यवशमानयेत्। मात्रागम सहस्राणि सुरापानशतानि च तत्क्षणात्तानि नश्यन्ति गणेशतीर्थवन्दनात्। नैवेद्यं वक्रतुण्डस्य नरो भुङ्क्ते तु भक्तितः राज्यदानसहस्राणि तेषां फलमवाप्नुयात्। कदाचित् पठ्यते भक्त्या हेरम्बस्य प्रसादतः शाकिनी डाकिनी भूतं प्रेतवेतालराक्षसाः ब्रह्मराक्षसकूष्माण्डाः प्रणश्यन्ति च दूरतः। भूर्जे वा ताडपत्रे वा दुर्गं हेरम्बमालिखेत्। करमूले धृतं येन करस्थाः सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथिवीदानशतानि च गजदानसहस्रं च गणेस्तवनात् फलम्। श्रीकृष्ण उवाच। वद शिव महानाथ पार्वती रमणेश्वर दैत्य संग्राम वेलायां स्मरणीयं किमीश्वर। ईश्वर उवाच। शृणु कृष्ण प्रवक्ष्यामि गुह्याद् गुह्यतरं महत्। गणेश दुर्ग दिव्यं च शृणु वक्ष्यामि भक्तितः। त्रिपुरा वध वेलायां स्मरणीयं कमीश्वरं। दिव्य दुर्ग प्रसादेन त्रिपुराणां वधः कृतः। श्रीकृष्ण उवाच। हेरम्बस्य दुर्गमिदं वद त्वं भक्तवत्सलम्। ईश्वर उवाच। शृणु वत्स प्रवक्ष्यामि दुर्गं वैनायकं शुभम्। संग्रामे च श्मशाने च अरण्ये चोरसंकटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्। प्राच्यां रक्षतु हेरम्बः आग्नेयामग्नितेजसा। याम्यां लम्बोदरो रक्षेत् नैऋत्यां पार्वती सुतः। प्रतीच्यां वक्रतुण्डश्च वायव्यां वरद प्रभुः। गणेशः पातु औदिच्याम् ईशान्यामीश्वरस्तथा। ऊर्ध्वं रक्षेद्धूम्रवर्णो यदस्थात् पापनाशनः। एवं दश दिशो रक्षेत् हेरम्बो विघ्ननाशनः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः कोटिजन्म कृतं पापम् एकावृत्तेन नश्यति। गणेशाङ्गारशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चरचितं येन त्रैलोक्यवशमानयेत्। मात्रागम सहस्राणि सुरापानशतानि च तत्क्षणात्तानि नश्यन्ति गणेशतीर्थवन्दनात्। नैवेद्यं वक्रतुण्डस्य नरो भुङ्क्ते तु भक्तितः राज्यदानसहस्राणि तेषां फलमवाप्नुयात्। कदाचित् पठ्यते भक्त्या हेरम्बस्य प्रसादतः शाकिनी डाकिनी भूतं प्रेतवेतालराक्षसाः ब्रह्मराक्षसकूष्माण्डाः प्रणश्यन्ति च दूरतः। भूर्जे वा ताडपत्रे वा दुर्गं हेरम्बमालिखेत्। करमूले धृतं येन करस्थाः सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथिवीदानशतानि च गजदानसहस्रं च गणेस्तवनात् फलम्। श्रीकृष्ण उवाच। वद शिव महानाथ पार्वती रमणेश्वर दैत्य संग्राम वेलायां स्मरणीयं किमीश्वर। ईश्वर उवाच। शृणु कृष्ण प्रवक्ष्यामि गुह्याद् गुह्यतरं महत् गणेश दुर्ग दिव्यं च शृणु वक्ष्यामि भक्तितः। त्रिपुरा वध वेलायां स्मरणीयं कमीश्वरं दिव्य दुर्ग प्रसादेन त्रिपुराणां वधः कृतः। श्रीकृष्ण उवाच। हेरम्बस्य दुर्गमिदं वद त्वं भक्तवत्सलम्। ईश्वर उवाच। शृणु वत्स प्रवक्ष्यामि दुर्गं वैनायकं शुभं संग्रामे च श्मशाने च अरण्ये चोरसंकटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्। प्राच्यां रक्षतु हेरम्बः आग्नेयामग्नितेजसा याम्यां लम्बोदरो रक्षेत् नैऋत्यां पार्वती सुतः प्रतीच्यां वक्रतुण्डश्च वायव्यां वरद प्रभुः गणेशः पातु औदिच्यां ईशान्यामीश्वरस्तथा ऊर्ध्वं रक्षेत् धूम्रवर्णो यदस्थात् पापनाशनः एवं दश दिशो रक्षेत् हेरम्बो विघ्ननाशनः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः कोटिजन्म कृतं पापम् एकावृत्तेन नश्यति। गणेशाङ्गारशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं च रचितं येन त्रैलोक्यवशमानयेत्। मात्रागम सहस्राणि सुरापानशतानि च तत्क्षणात्तानि नश्यन्ति गणेशतीर्थवन्दनात्। नैवेद्यं वक्रतुण्डस्य नरो भुङ्क्ते तु भक्तितः राज्यदानसहस्राणि तेषां फलमवाप्नुयात्। कदाचित् पठ्यते भक्त्या हेरम्बस्य प्रसादतः शाकिनी डाकिनी भूतं प्रेत वेताल राक्षसाः ब्रह्म राक्षस कूष्माण्डाः प्रणश्यन्ति च दूरतः। भूर्जे वा ताडपत्रे वा दुर्गं हेरम्बमालिखेत् करमूले धृतं येन करस्थाः सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथिवीदानशतानि च गजदानसहस्रं च गणेस्तवनात् फलम्।